भोजनं सिद्धम् अस्ति, आगच्छतु। माता, रोटिकामस्ति वा? व्यञ्जनं किम् अस्ति? भिण्डीनकस्य व्यञ्जनं। भिण्डीनकस्य वा? तथा मा वदतु। यदा सर्वं खादति तदा एव भवत्याः आरोग्यं सम्यक् भवति। भवत्याः दिनं कथम् आसीत्? अद्य शालायां गीतगायन स्पर्धा आसीत्। अहं संस्कृतममभाषा गीतं गीतवती। सम्यक् आसीत्। परश्वः फलितांशम् आगच्छति। फलितांशस्य चिन्ता मा करोतु। भवती भागं गृहीतवती किल, तद् मुख्यम्। आम् सत्यम्। भवत्याः परीक्षा कदा भविष्यति राधे? अग्रिममासे भविष्यति। गणितविषये सहायम् अपेक्षितम्। निश्चयेन कुर्वः। आम् सत्यम्। अग्रिमभानुवासरे मम कार्यालये परिवारदिनम् अस्ति। तत्र सर्वेषां कृते क्रीडा स्पर्धा सर्वं भविष्यति। वयं गमिष्यामः। आम् गमिष्यामः। गमिष्यामः। गतवर्षे अहं बहुमानम् अपि प्राप्तवती। बहु सम्यक् भवति। अस्तु राधा, भोजनं समापयतु। श्वः शालां शीघ्रं गन्तव्यम् अस्ति। अस्तु पिता।